शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्भक्तारमावीत् आवीर्माम् आवीर्भक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति परं तदेशाभ्युक्तः सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनीतमुदायः परमेभ्यो सोऽर्पुदे सर्वं कामान् सदा ब्रह्मणाधिपश्चितेति तस्मात् गाये तस्मात् आत्मनः आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अद्यपृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषो अन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदभ्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश्च पृथिवीगश्रिताः अतो अन्नेनैव जीवन्ति अतैन दपीयन्त्यं ततः अन्नमित्यभूतानां ज्येष्ठं तस्मात् सर्वोक्तमुच्यते सर्वं वै तेनैवाप्नुवन्ति येनं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठं तस्मात् सर्वं